ॐ नमो नारायणाय। श्रीविष्णुरष्टाविंशतिनाम स्तोत्रम्। अर्जुन उवाच, किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि च चक्षुकेशवा। श्रीभगवान् उवाच, मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम्, अनन्तं कृष्णगोपालं जगतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च, कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्यां एकादश्यां तथैव च, सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च, मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच, किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि च चक्षुकेशवा। श्रीभगवान् उवाच, मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम्, अनन्तं कृष्णगोपालं जगतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च, कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्यां एकादश्यां तथैव च, सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च, मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच, किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि च चक्षुकेशवा। श्रीभगवान् उवाच, मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम्, अनन्तं कृष्णगोपालं जगतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च, कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्यां एकादश्यां तथैव च, सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च, मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच, किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि। तानि चाचक्ष्व केशव। श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशव। श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशव। श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशव। श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्षुकेशवा। श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्षुकेशवा। श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्षुकेशवा। श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं। गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्यां एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्षुकेशवा। श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्यां एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्षुकेशवा। श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्यां एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः प्रमुच्यते।